नमो नमः। न्यायसिद्धान्तमुक्तावल्याः पाठे भवतां स्वागतम्। ह्यः मया सामान्यनिरूपणप्रकरणे विरामः कृतः आसीत्। अद्य जातिबाधकानां विषये चर्चा क्रियते। तत्र नैयायिकाः एवं वदन्ति यत् सन्ति तावत् जातिबाधकानि, यतोहि सर्वमपि यत्किञ्चिदपि समानतया प्रतीतं भवति, अनुगततया प्रतीतं भवति, तत्सर्वमपि जात्यात्मकमेव विद्यते इति न। यतोहि सामान्यस्य निरूपणं यदा कृतमस्ति तत्र व्युत्पत्तिलभ्यः कः अर्थः समुपस्थितः भवति। समानानां भावः सामान्यं, तर्हि समानानां भावः सामान्यम् इति रीत्या सामान्यपदस्य व्युत्पत्तिः प्रदर्शिता भवति। अर्थात् समानानां यः धर्मः स एव जातिः स्यात् इति प्रतीयते। सामान्यलक्षणसन्निकर्षविषये यदा चर्चा क्रियते तत्र सामान्यपदेन जातिरेव गृहीता भवति इति न, अपितु अन्येपि धर्माः जातिभिन्नाः अपि सामान्यपदेन गृहीताः भवन्ति। अतएव सामान्यम् इति पदं अत्र यत् प्रयुक्तम् अस्ति तस्य अर्थः व्युत्पत्तिलभ्यः किं वा सामान्यतः कीदृशः मनसि प्रतिभासते, स अर्थस्तु एतादृशः भवति। अनुगतप्रतीतिविषयो योऽर्थः स एव सामान्यम् इति प्रतीयते। अर्थात् यत्र तावत् यम् अर्थम् आधारीकृत्य अनुगता प्रतीतिर्भवति तत् सामान्यम् इति प्रतीयते। तर्हि किं यत्किञ्चिदपि वस्तु यदाधारीकृत्य अनुगता प्रतीतिर्भवति, यथा अयं घटः इति अनुगता प्रतीतिर्भवति, सर्वामपि घटव्यक्तिं दृष्ट्वा तत्र अयं घटः इति प्रतीतिर्जायते, सा चैषा अनुगता प्रतीतिर्भवति। तथैव पटव्यक्तिं दृष्ट्वा अयं पटः इति अनुगता प्रतीतिर्जायते। तथैव गां व्यक्तिं दृष्ट्वा अयं गौः इति अनुगता प्रतीतिर्जायते। तर्हि अनुगतप्रतीतिविषयः भवति सामान्यम्। तर्हि किम् अनुगतप्रतीतिविषयः सर्वोऽपि सामान्यं भवति? किं वा किञ्चित् तादृगस्ति यत् अनुगतप्रतीतिविषयं सदपि सामान्यं न भवति? तत्र सामान्यस्य यल्लक्षणं प्रतिपादितं तल्लक्षणम् अनुगतप्रतीतिविषये सर्वत्र न गच्छति। तथा च नित्यत्वे सति अनेकसंवेतत्वम् इति प्रोक्तमस्ति। घटवतां सामान्यं भवति घटः, यतोहि अयं घटवान् इति अनुगता प्रतीतिः जायते। दण्डवतां सामान्यं भवति दण्डः, यतोहि दण्डवान् इति अनुगता प्रतीतिर्जायते। परन्तु नित्यत्वे सति अनेकसंवेतत्वरूपं लक्षणं घटे न गच्छति, पटे न गच्छति, दण्डे न गच्छति। तथैव तादृशाः अनेके अन्येपि धर्माः भवन्ति यत्र अनुगतप्रतीतिविषयत्वं यद्यपि विद्यते, परन्तु अनुगतप्रतीतिविषयत्वे सत्यपि तत्र सामान्यता न भवति, जातिरूपता तस्य न भवति। तर्हि केषाम् एतादृशानां जातिरूपता न भवति इति प्रश्ने अत्र तावद् मुक्तावल्यां प्रतिपादितम् इयं कारिका वस्तुतः उदयनाचार्यस्य भवति। उदयनाचार्यैः एतेषां जातिबाधकानां संग्रहः स्वस्मिन् ग्रन्थे, स्वकीये ग्रन्थे कृतः। व्यक्तेरभेदस्तुल्यत्वं संकरोथानवस्थितिः रूपहानिरसम्बन्धो जातिबाधकसंग्रहः। तर्हि जातिबाधकानाम् एषः संग्रहः। व्यक्तेरभेदः प्रथमं भवति जातिबाधकः, तुल्यत्वं द्वितीयं जातिबाधकं भवति,
संकरः तृतीयो जातिबाधकः, अनवस्थितिः अनवस्था चतुर्थी जातिबाधिका भवति, रूपहानिः पंचमी जातिबाधिका भवति, असंबन्धः षष्ठः जातिबाधकः भवति। तर्हि अनया रीत्या षड् जातिबाधकाः भवन्ति। तर्हि प्रथमं तावत् व्यक्तेरभेदः। व्यक्तेरभेदो नाम एक व्यक्तिमात्र वृत्तित्वम्। एक व्यक्तिमात्र वृत्तित्वं भवति व्यक्तेरभेदः। तच्च एकमात्र वृत्तिधर्मस्य जातित्वे बाधकं भवति। तथा हि अनुगता प्रतीतिः एकस्मिन्नपि व्यक्तौ भवितुमर्हति, एकस्यामपि व्यक्तौ भवितुमर्हति। इदमाकाशम् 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 इति प्रतीतिः एकस्यामपि आकाशव्यक्तौ भवितुमर्हति। तर्हि यदि एकस्यामपि आकाशव्यक्तौ इयं प्रतीतिर्भवति इदमाकाशम् इदमाकाशं, तर्हि किम् एतादृशप्रतीतिबलात् आकाशत्वं जातिः इति स्वीकर्तव्यम्। यतो हि अनुगत प्रतीति विषयत्वं जातेर्भवति, तर्हि किम् अनया रीत्या एकमात्र वृत्ति धर्मत्वात् धर्मत्वेपि आकाशत्वस्य जातित्वं स्वीकर्तव्यं। यतो हि इयं तावत् अनुगत प्रतीति विषया भवति, अनुगत प्रतीति विषयत्वम् अत्र समायाति। तर्हि यदि अनुगत प्रतीति विषयत्वम् अत्र समायाति, तर्हि किं तस्याः जातित्वं स्वीकर्तव्यं। तर्हि एवं प्रोक्तं व्यक्तेरभेदः जातिबाधकः भवति। अर्थात् व्यक्तेः अभेदरूपस्य जातकस्य बाधकस्य सत्वात्। तत्र अत्र व्याख्याकृद्भिः प्रोच्यते एक व्यक्ति मात्र वृत्ति धर्मस्तु जातिर्न भवति। तत्र कारणमिदं यतो हि जातिकल्पिकायाः अनुगतधियः अभावात्। जातिकल्पिकायाः अनुगतधियः अभावात् तत्र जाति एकमात्र वृत्ति धर्मस्य जातित्वं न स्वीकर्तव्यम्। तर्हि उच्यते द्रव्यकीर्णावल्यां वस्तुतः उदयनाचार्यैः एवं प्रतिपादितमस्ति यत् वस्तुतः व्यक्तेरभेदः एकव्यक्तिकत्वम् आकाशत्वादेः जातित्वे बाधकं भवति। तर्हि आकाशत्वं जातिर्न भवति, यतो हि आकाशत्वम् एकव्यक्तिमात्रवृत्तिधर्मः। तर्हि यस्तावद् एकव्यक्तिमात्रवृत्तिः धर्मः सः सर्वोऽपि धर्मः जातिर्न भवति इति अवगन्तव्यं सर्वत्रापि। द्वितीयं भवति तुल्यत्वं। किं तावत् तत्तुल्यत्वं? तर्हि तुल्यत्वविषये प्रोच्यते तुल्यव्यक्तिवृत्तित्वं। तुल्यव्यक्तिवृत्तित्वं तथा पश्यतु, अयं घटः अयं घटः अयं घटः इति अनुगता प्रतीतिर्भवति। तत्रैव तास्वेव व्यक्तिषु अयं कलशः अयं कलशः अयं कलशः इति अनुगता प्रतीतिरपि भवति। तर्हि यथा अयं घटः अयं घटः अयं घटः इति अनुगत प्रतीतिबलात् घटत्वं जातिः इति स्वीकर्तव्यं, तर्हि किम् अयं कलशः अयं कलशः अयं कलशः इति अनुगत प्रतीतिबलात् कलशत्वं जातिः स्वीकर्तव्या। तत्र नैयायिकाः वदन्ति नैवमस्ति, यतो हि अनया रीत्या तु जातीनाम् आनन्त्यं भवेत्, तच्च समुचितं नास्ति। वस्तुतस्तु अयं घटः इति अनुगत प्रतीतिर्या भवति, सा अनुगत प्रतीतिः यम् अर्थम् आधारीकृत्य भवति, यम् अर्थं विषयीकृत्य भवति, तमेव अर्थं विषयीकृत्य अयं कलशः अयं कलशः अयं कलशः इति अनुगता प्रतीतिरपि जायते। तर्हि यथा उभयत्रापि अनुगत प्रतीतिबलात् द्वयोः वस्तुतः अनयोर्द्वयोर्धर्मयोर् भेदः नास्ति। पदप्रयोगे भेदः, परन्तु वस्तुतस्तु द्वयोर्धर्मयोर्भेदो न भवति। घटत्वम् अन्यः कश्चन धर्मः, कलशत्वम् अन्यः कश्चन धर्मः इति न।
अपितु घटत्वकलशत्वयोर्द्वयोरपि एकस्या एव जातित्वं स्वीकर्तव्यम्। तत्र एकैव जातिः विद्यते, सैव जातिः घटत्व इति पदेनापि अभिधीयमाना भवति, कलशत्वपदेनापि सैव जातिरभिधीयमाना भवति। यदि कश्चन अन्योपि पर्यायवाची शब्दः विद्यते तर्हि तत्रापि त्वपदं योजयित्वा या जातिरायाति सा जातिरपि वस्तुतः भिन्ना न भवति। अतएव अत्र उच्यते किं नाम तुल्यत्वं स्वभिन्न जाति समनीयतत्वम् इति यावत्। स्वभिन्न जाति समनीयतत्वं, स्वभिन्न जाति समनीयतत्वं नाम स्वं नाम कलशत्वं धृतं, स्वं कलशत्वं, तद्भिन्ना जातिः घटत्व जातिः, तर्हि तद्भिन्न जाति घटत्व समनीयतत्वं कलशत्वे विद्यते, तर्हि कलशत्वं जातिर्न भवति, कलशत्वस्य जातित्वे इदं बाधकं। तर्हि अनया रीत्या यत्र कुत्रचिदपि समनीयता जातिः एकैव भवति इति अभिप्रायः। अर्थात् यत्र समनय्यत्वमस्ति तत्र वस्तुतः एकस्या एव जातेः स्वीकरणं भवति, अनेकासां जातीनां स्वीकरणं न भवति। यथा घटवृत्ति जातिर्भवति घटत्वं जातिः, सा जातिः कलशत्वम् इति भवान् वदति चेत् तदपि काचित् समस्या नास्ति। तत्र समस्या केवलम् एतादृशी विद्यते यत् घटत्व कलशत्वयोर्द्वयोर्जातित्वं न भविष्यति, एकस्या एव जातित्वं भविष्यति। तर्हि एवम् अवगन्तव्यम्, एकैव जातिः भवति, सैव जातिः अनुगतप्रतीतेः आधारीभूता, तां जातिम् आधारीकृत्यैव अनुगता प्रतीतिर्जायते। अयं कलशः इति प्रतीतिः, अयं घटः इति प्रतीतिः। तर्हि सर्वः अपि तुल्यव्यक्तिकस्थले तुल्यव्यक्तिवृत्तित्वं यत्र आयाति तत्र सर्वत्र एवमेव भवति तुल्यत्वम्। अतएव घटत्वकलशत्वादीनां जातीनां भेदे इदं बाधकं भवति। द्वयोरपि जातित्वं न भवति, एकस्या एव जातित्वं भवति। तर्हि यदि कुत्रचित् एतादृशी स्थितिर्विद्यते, यथा पश्यतु सिंहपदं भवति, सिंहशब्दस्य अनेके पर्यायवाची शब्दाः भवन्ति, सिंहः, हरिः, पञ्चास्यः। तर्हि सिंहत्वं, हरित्वं, पञ्चास्यत्वम् एतत् सर्वमपि जातिर्न भवति। अर्थात् सिंहत्व, हरित्व, पञ्चास्यत्वादीनां सर्वेषामपि जातित्वं नैव स्वीक्रियते, परन्तु तत्र एकैव जातिरस्ति, यां जातिम् आधारीकृत्य यां जातिं विषयीकुर्वन्ति एतादृशी प्रतीतिर्जायते। तर्हि तामेव जातिं विषयीकुर्वन्त्यः सर्वा अपि एताः प्रतीतयः जायन्ते। तर्हि हरिः इति प्रतीतिर्या भवति, सिंहः इति या प्रतीतिर्भवति, पञ्चास्यः इति या प्रतीतिर्भवति, सा सर्वापि प्रतीतिः एकामेव जातिम् आधारीकृत्य एकामेव जातिं विषयीकृत्य भवति इति अवगन्तव्यम्। अनन्तरं भवति संकरः। व्यक्तेरभेदस्तुल्यत्वं संकरः, संकरोऽपि जातिबाधकः। तर्हि किं नाम साङ्कर्यं, तस्य विषये प्रोच्यते परस्परात्यन्ताभावसमानाधिकरणधर्मयोः एकत्र समावेशः संकरः। यत्र तावत् परस्परसमानाधिकरणयोः धर्मयोः एकत्र समावेशः भवति तत्र साङ्कर्यं भवति। यथा पश्यतु, अत्र उदाहरणं दीयते, यथा भूतत्व मूर्तत्वयोः, भूतत्वं मूर्तत्वं च। तर्हि भूतत्वं जातिर्भवति, मूर्तत्वं वा जातिर्भवति, किं वा न भवति इति प्रश्नः। तत्र पश्यतु, तत्र वैशेषिकसम्प्रदाये पृथिवी जल तेजो वायवाकाशाः, पृथिवी जल तेजो वायवाकाशानाम् एतेषां पञ्चानां भूतत्वं भवति। पुनश्च
पृथिव्यप्तेजो वायुमनसां मूर्तत्वं भवति। तर्हि प्रश्नः भवति आकाशेऽपि प्रतीतिः भवति भूतमिति, पृथिव्यामपि प्रतीतिर्भवति भूतमिति, जलेऽपि तेजस्यपि वायावपि, तर्हि एतत्र एतेषु पञ्चस्वपि भूत इति प्रतीतिर्जायते। इदं भूतम् इदं भूतम् इदं भूतम् इति प्रतीतिर्जायते। तथैव पृथिवी जल तेजः तेजो वायु मनस्सु एतेषु पञ्चसु इदं मूर्तम् इदं मूर्तम् इदं मूर्तम् इत्याकारिका प्रतीतिर्जायते। तर्हि अनुगत प्रतीत्योः सद्भावात् भूतत्वमपि जातिः मूर्तत्वमपि जातिः स्यात् इति पूर्वपक्षः समुपस्थितो भवति। तत्र तावत् नैयायिकाः एवं वदन्ति यत् नानयोर्जातित्वं भवति। कुतः? तत्र कारणमिदम्, अत्र साङ्कर्यमस्ति। कथं साङ्कर्यं पश्यतु। परस्परात्यन्ताभावसमानाधिकरणधर्मयोः एकत्र समावेशः। तर्हि भूतत्वं यत्र नास्ति तत्र मूर्तत्वम् अस्ति मनसि, मूर्तत्वं यत्र नास्ति आकाशे तत्र भूतत्वं विद्यते। तर्हि परस्परात्यन्ताभावसमानाधिकरणत्वम् अनयोर्धर्मयोर्भवति। तर्हि परस्परात्यन्ताभावसमानाधिकरणयोः अनयोः धर्मयोः पृथिव्यप्तेजो वायुषु चतुःषु द्रव्येषु द्वयोरपि समावेशः, एकत्र समावेशः द्वयोर्भवति। तर्हि किम् आगतम्? अत्र साङ्कर्यदोषः समुपस्थितः। तर्हि साङ्कर्यदोषवशाद् अनयोर्द्वयोः जातित्वं न स्वीक्रियते। मूर्तत्वमपि जातिर्न भवति भूतत्वमपि जातिर्न भवति इति नैयायिकाः वदन्ति। तर्हि किं नाम भूतत्वं, किं नाम मूर्तत्वं? तत्र यथा पश्यतु, व्याख्यानस्य प्रारम्भे एव मया प्रोक्तमासीत् घटवान् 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 इति अनुगता प्रतीतिर्जायते, दण्डवान् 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 इत्याकारिकापि अनुगता प्रतीतिर्जायते। तर्हि एतादृश्यः अनुगताः प्रतीतयः घटस्य जातित्वं नैव साधयन्ति। कुतः? नित्यत्वे सति अनेकसंवेदत्वम् अस्ति चेत् तदा जातित्वं भवेत्, परन्तु घटस्य नित्यत्वं नास्ति, अनेकत्वम् अनेकसंवेदत्वम् अपि नास्ति। तर्हि नित्यत्वे सति अनेकसंवेदत्वं घटे नास्ति, तथैव नित्यत्वे सति अनेकसंवेदत्वं दण्डे नास्ति। तर्हि अनुगतप्रतीतिसद्भावेपि घटदण्डादीनां जातित्वं न भवति। कुतो जातित्वं न भवति? तत्र इदमेव कारणं यत् अनुगतप्रतीतिसत्त्वेपि तत्र जातेः लक्षणं नैव समन्वेति। तत्र इदमेव कारणं यत् नित्यत्वं नास्ति तस्य। घटो न नित्यः, दण्डोऽपि न नित्यः। तर्हि यदि तस्य नित्यत्वं नास्ति, पुनश्च अनेकसंवेदत्वमपि तत्र नास्ति, तर्हि कथं जातित्वं भवेत्? तथैव अत्रापि यदिदं मूर्तत्वमस्ति, यदिदं भूतत्वमस्ति, तर्हि अनयोर्द्वयोर्जातित्वं नास्ति। कुतः? अनयोः वस्तुतः सखण्डोपाधित्वं भवति, सखण्डोपाधित्वम् अनयोर्भवति। अर्थात् भूतत्वं विभज्य अवगन्तुं शक्यं। किं नाम भूतत्वं? बहिरिन्द्रियग्राह्यविशेषगुणवत्वमेव भूतत्वं। तर्हि बहिरिन्द्रियग्राह्यो यो विशेषगुणः, तं विशेषगुणम् आधारीकृत्य एषा अनुगता प्रतीतिर्जायते इति अभिप्रायः। तर्हि अनुगतप्रतीतिबलादेव एतद् नैव अवगन्तव्यं यत् तस्याः प्रतीतेः आधारभूतः भूतं किञ्चित् सामान्यमस्ति। यथा दण्डवान् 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 इत्याकारिकाः अनुगतप्रतीतिः पश्यन् कश्चन यदि दण्डस्य सामान्यत्वं निर्धारयितुं प्रयतते तर्हि तत् सम्यक् न भवति। तथैव अत्रापि अस्मिन् स्थलेपि बहिरिन्द्रियग्राह्यविशेषगुणवत्वात् इदं भूतम् इदं भूतम् इदं भूतं, यतोहि बहिरिन्द्रियग्राह्यविशेषगुणवत्वं पृथिव्यामपि विद्यते,
बहिरिन्द्रियग्राह्य विशेषगुणवत्वं जलेऽपि विद्यते। यथा बहिरिन्द्रियग्राह्यो विशेषगुणः भवति गन्धः, स गन्धः पृथिव्याम् अस्ति। रसोऽपि विद्यते, स्पर्शोऽपि विद्यते। तथैव जलेऽपि बहिरिन्द्रियग्राह्य विशेषगुणवत्वं विद्यते, रसः विद्यते, सांसिद्धिकद्रवत्वं विद्यते। तथैव तेजस्यपि बहिरिन्द्रियग्राह्यो विशेषगुणः विद्यते, वायावपि बहिरिन्द्रियग्राह्यो विशेषगुणः विद्यते। तथैव आकाशेऽपि बहिरिन्द्रियग्राह्यो विशेषगुणः शब्दः विद्यते इति पृथिव्यप्तेजो वायवाकाशानां भूतत्वं निर्वहति। तर्हि इदं भूतत्वं वस्तुतः जातिरूपं न भवति, बहिरिन्द्रियग्राह्य विशेषगुणवत्वरूपं भवति, बहिरिन्द्रियग्राह्य विशेषगुणात्मकं भवति। यथा दण्डवान् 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 इत्यत्र दण्डरूपं भवति एतत् अनुगतप्रतीतिकारणम्। घटवान् घटवान् इत्यत्र घटरूपं भवति अनुगतप्रतीतिकारणं। तथैव अत्रापि पुनश्च किं नाम तत् मूर्तत्वं? मूर्तत्वं च क्रियावत्वं। तर्हि क्रियावद् यद् भवति तद् मूर्तमित्युच्यते। पश्यतु, तत्र वैयाकरणैः तत्र कुत्रचित् प्रतिपाद्यते, केचन शब्दाः जातिप्रवृत्तिनिमित्तकाः भवन्ति, केचन शब्दास्तु क्रियाप्रवृत्तिनिमित्तकाः अपि भवन्ति। यथा पाचक इति, तर्हि अयं पाचकः अयं पाचकः अयं पाचकः इति रीत्या किं पाचकत्वमपि जातिर्भवति, पाचकत्वं जातिर्न भवति। यथा गौः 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 इति अनुगतप्रतीतिबलात् गोत्वं जातिः, तथैव पाचकः पाचकः इति अनुगतप्रतीतिबलात् पाचकत्वं जातिर्न भवति। यस्तावत् पचति स पाचक इत्युच्यते। तर्हि पाचकत्वं पचनक्रियाकर्तृत्वं, तर्हि पचनक्रियाकर्तृत्वरूपं पाचकत्वं भवति, तत्पाचकत्वं तु जातिर्न भवति। तथैव अत्रापि किं भवति? तत् मूर्तत्वं। मूर्तत्वं जातिर्न भवति, मूर्तत्वं भवति क्रियावत्वं। यत्र तावत् क्रियावत्वं तस्यैव मूर्तत्वं भवति। तर्हि क्रियावत्वम् आधारीकृत्य, क्रियामेव आधारीकृत्य इदं मूर्तम् इदं मूर्तम् इदं मूर्तम् इति अनुगता प्रतीतिर्जायते। अत एव पृथिव्यप्तेजो वायुमनसां मूर्तत्वं निर्वहति। तर्हि मूर्तत्वस्य जातित्वस्वीकारे किमपि प्रयोजनं नास्ति। इदानीं तावत् अत्र किञ्चिन् मतान्तरं विद्यते, तन्मतान्तरमपि चर्चनीयम् इति प्रतीयते। तस्यापि चर्चा करणीया भवति। यतोहि अयं प्रश्नः भवति, साङ्कर्यस्य जातिबाधकत्वे किं मानं? साङ्कर्यं जातिबाधकं भवति इत्यत्र प्रमाणं किं? कुतस्तावत् साङ्कर्यस्य जातिबाधकत्वं स्वीक्रियते? तर्हि विद्यते तावत् एतादृशः कश्चन नियमः स्वीकरणीयः, यत् याः जातयः भवन्ति तासां सर्वासामपि जातीनां परस्परव्याप्यव्यापकभावः स्वीकर्तव्यः। अर्थात् काचित् जातिर्व्यापिका भवति, काचित् जातिर्व्याप्या भवति। एवं न भवितुमर्हति यत् द्वे जाति गृहीते, परन्तु तत्र द्वयोः जात्योर्मध्ये काचिदपि जातिर्व्याप्या न भवति, काचिदन्या जातिर्व्यापिका न भवति इति न भवितुमर्हति। अर्थात् यतोहि पूर्वमेव उक्तं, पश्यतु, सामान्यं द्विविधं प्रोक्तं परं चापरमेव च। परं जातिः अपरं जातिः च। अपरमपि सामान्यं भवति, परमपि सामान्यं भवति। तर्हि परापरभावः अनुपपन्नः यदि साङ्कर्यस्य जातिबाधकत्वं न स्वीक्रियते चेत्। तर्हि पश्यतु, अत्र यदि साङ्कर्यस्य जातिबाधकत्वं न भवेत् तर्हि मूर्तत्व भूतत्वयोः जातित्वं स्वीकृतं भवेत्। पश्यतु, तर्हि का स्थितिः? भूतत्वं व्यापकीभूतः वा, मूर्तत्वं वा व्यापकीभूतं? नानयोः कयोश्चिदपि व्यापकत्वं व्याप्यत्वं च स्वीकर्तुं शक्यं। यतोहि भूतत्वं यत्र नास्ति तत्र मूर्तत्वं विद्यते,
मूर्तत्वं यत्र नास्ति तत्र भूतत्वं विद्यते। तर्हि सामान्यं द्विविधं प्रोक्तं परं चापरमेव च इति रीत्या सामान्यस्य यद् वर्गीकरणं विहितमस्ति तद् वर्गीकरणमेव खण्डितं भवेत्, वर्गीकरणमेव समुचितं न भवेत्। तस्य वर्गीकरणस्य अयम् अभिप्रायः यत् यदि काचिदपि जातिर्यदि गृहीता, यदि द्वे जाति गृहीते तर्हि द्वयोः जात्योः एकस्याः जातेः व्यापकत्वम् अपरस्याः जातेः व्याप्यत्वम् आवश्यकम्। यस्याः व्याप्यत्वं तस्याः अपरजातित्वं, यस्याः व्यापकत्वं तस्याः परजातित्वम् आवश्यकमस्ति। परन्तु सांकर्यस्य जातिबाधकत्वं न स्वीक्रियते चेत् तर्हि एतत् स्वीकरणम् असङ्गतं भविष्यति। यतोहि भूतत्वमूर्तत्वयोः जातित्वस्वीकारेऽपि अनयोर्द्वयोः परस्परं व्याप्यव्यापकभावः न भवितुमर्हति। भूतत्वं मूर्तत्वं प्रति व्यापकं न भवितुमर्हति, न वा मूर्तत्वं प्रति भूतत्वं व्यापकं भवितुमर्हति। तर्हि कस्याः परजातित्वं कस्याः अपरजातित्वम् एतत् स्पष्टं न भवति। अत्र सर्वथैव तन्निर्धारयितुम् अशक्यं भविष्यति। अत एव सांकर्यस्य जातिबाधकत्वं स्वीकर्तव्यम् इति प्राचीनाः वदन्ति। अत एव ते एवं प्रतिपादयन्ति यत् स्वसामानाधिकरणे स्वाभावसामानाधिकरणे उभयसम्बन्धेन जातिविशिष्टजातित्वावच्छेदेन स्वसमानाधिकरणाभाव प्रतियोगित्वाभावः इति नियमः। तर्हि अस्यायम् अभिप्रायः भवति यत्र तावत् स्वसामानाधिकरणं स्वाभावसामानाधिकरणम् एतद्द्वयमपि आयाति तत्र स्वसमानाधिकरणाभाव प्रतियोगित्वाभावः इति तत्र नियमः। यथा पश्यतु, घटत्व पृथिवीत्वयोः अनयोर्द्वयोः जात्योः यदा ग्रहणं कृतं घटत्वं स्वपदेन गृहीतं। घटत्वसामानाधिकरणं पृथिवीत्वे आयाति, घटत्वाभावसामानाधिकरणमपि पृथिवीत्वे आयाति। कुतः? यतोहि घटत्वं घटे विद्यते तत्रापि पृथिवीत्वम् अस्ति, घटत्वं पटे नास्ति तत्रापि पृथिवीत्वम् अस्ति। तर्हि स्वसामानाधिकरणे स्वाभावसामानाधिकरणम् एतद्द्वयमपि आयाति कुत्र? पृथिवीत्वे। अर्थात घटत्वविशिष्टायां पृथिवीत्वजातौ एतद्द्वयमपि आयाति। तत्र पृथिवीत्वे स्वसमानाधिकरण अभाव प्रतियोगित्वाभावः इति नियमः। अर्थात स्वं नाम घटत्वं, घटत्वाधिकरणे यो अभावः तस्य अभावस्य प्रतियोगी पृथिवीत्वं न भवति इति नियमः भवति। तर्हि एतादृशः नियमः घटत्वपृथिवीत्वयोः विषये संयोजयितुं शक्यः। परन्तु यदि सांकर्यस्य जातिबाधकत्वं न स्वीक्रियते तर्हि एतादृशनियमः भूतत्वमूर्तत्वयोर्योजयितुम् अशक्यः। यतोहि भूतत्वसामानाधिकरणं भूतत्वाभावसामानाधिकरणम् एतद्द्वयमपि भूतत्वविशिष्टमूर्तत्वे आयाति। तथैव मूर्तत्वसामानाधिकरणं मूर्तत्वाभावसामानाधिकरणम् एतद्द्वयमपि मूर्तत्वविशिष्टभूतत्वे आयाति। यतोहि भूतत्वस्य अधिकरणं भवति पृथिवी जल तेजो वायवः अधिकरणानि भवन्ति, तत्र मूर्तत्वं विद्यते। पुनश्च भूतत्वस्य अधिकरणम् आकाशं भवति, तत्र मूर्तत्वं नास्ति। तथैव भिन्नापि पद्धतिः स्वीकर्तुं शक्या। मूर्तत्वस्य अधिकरणं पृथिवी जल तेजो वायवः भवन्ति, तत्र भूतत्वं विद्यते। परन्तु मूर्तत्वस्य अधिकरणं मनः अपि भवति, तत्र भूतत्वं नास्ति। तर्हि किं भवति? स्वसमानाधिकरण अभाव प्रतियोगित्वाभावः इति नैव आगमिष्यति। यतोहि स्वसमानाधिकरण अभाव प्रतियोगित्वमेव भूतत्वे आयाति। यदि मूर्तत्वं गृहीतं चेत् तर्हि मूर्तत्वस्य वैशिष्ट्यं भूतत्वे विद्यते। यतोहि मूर्तत्वस्य अधिकरणे पृथिव्यां मूर्तत्वं भूतत्वम् अस्ति, पुनश्च मूर्तत्वस्य अधिकरणे मनसि भूतत्वं नास्ति। तर्हि स्वसामानाधिकरणमपि आयाति,
स्वाभाव सामानाधिकरणमपि आयाति। अनया रीत्या संबंधद्वयेन भूतत्व मूर्तत्व वैशिष्ट्यं भूतत्वे आयाति, परन्तु भूतत्वे मूर्तत्वाधिकरण वृत्ति अभाव प्रतियोगित्वाभावः नायाति। यतो हि मूर्तत्वाधिकरणे मनसि भूतत्वस्य अभावः एव विद्यते। तर्हि अस्य नियमस्य सारांशः एतादृशः एव भवति यत् वस्तुतः यदि सांकर्यस्य जातिबाधकत्वं न स्वीक्रियते चेत् तर्हि परापरभेदेन सामान्यस्य द्वैविध्य नियमभङ्गः भवेत्। यतो हि परं चापरमेव च, परं सामान्यं भवति अपरं सामान्यं भवति। तर्हि अयम् अभिप्रायः कदाचिदपि यदि द्वे जाति गृहीते तर्हि द्वयोः जात्योः कस्यचन परत्वं स्यात्, कस्यचन अपरत्वं भवेत्। तर्हि यदि द्वयोः परस्परम् अत्यन्तं वैयधिकरण्यं नास्ति चेत् तदा, यदि वैयधिकरण्यम् अस्ति सा तु अन्या कथा। यथा घटत्वं गृहीतं पटत्वं गृहीतं, द्वयोः वैयधिकरण्यम् अस्ति, तर्हि द्वयोः वैयधिकरण्यम् अस्ति चेत् तर्हि तत्र एवं न वक्तुं शक्यते किं परत्वं कुत्र विद्यते, अपरत्वं कुत्र विद्यते। परन्तु द्वयोः समानाधिकरणयोः जात्योः सर्वदापि परापरत्वनियमः, समानाधिकरणजातीनां परापरत्वनियमः नियमभङ्गः भवेत्। अत एव सांकर्यस्य जातिबाधकत्वं स्वीकर्तव्यम् इति प्राचीनाः वदन्ति। नवीनास्तु एवं वदन्ति यद् एतादृशनियमे किमपि प्रमाणं नास्ति, अत एव एतादृशः नियमः नैव स्वीकर्तव्यः इति सांकर्यस्य जातिबाधकत्वं ते न स्वीकुर्वन्ति। यद्यपि सांकर्यस्य जातिबाधकत्वं न स्वीकुर्वन्ति ते, तदानीमपि भूतत्व मूर्तत्वयोः जातित्वं ते स्वीकुर्वन्ति इति न। भूतत्वं जातिर्न भवति यतो हि सखण्डोपाधिरूपं तद् भवति, मूर्तत्वं जातिर्न भवति यतो हि तदपि सखण्डोपाधिरूपं भवति। अनवस्था तु जातेः जातिमत्वे भवति। तत्र व्यक्तेरभेदस्तुल्यत्वं संकरः, अनन्तरम् आयातम् अनवस्था। अनवस्था नाम अप्रामाणिक कल्पना विश्रान्तेरभावः। अनवस्था, अनवस्था नाम सा उच्यते यत्र अप्रामाणिक कल्पना विश्रान्तिर्न भवेत्। अर्थात अप्रामाणिका या कल्पना, तस्याः कल्पनायाः यदि विश्रान्तिर्न भवति चेत् तर्हि सा कल्पना भवति अनवस्था। यथा पश्यतु, यदि कश्चन एवं वदति जातिषु जातित्वम् अस्ति, जातिषु जातित्वं यदस्ति तर्हि तज्जातित्वं जातिरस्ति न वा? कुतः? यतो हि तत्रापि अनुगता प्रतीतिर्भवति। घटत्वं जातिः, पटत्वं जातिः, मठत्वं जातिः, द्रव्यत्वं जातिः, पृथिवीत्वं जातिः, अनया रीत्या अनुगता प्रतीतिर्जायते सर्वत्रापि। तर्हि यदि सर्वत्रापि अनुगता प्रतीतिर् अनया रीत्या जायते तर्हि एतासु सर्वासु जातिषु विद्यमाना काचित् जातिः स्वीकर्तव्या। सा का जातिर्भवति? सा जातिर्भवति जातित्वजातिः। तर्हि नैयायिकाः अत्र एवं ब्रुवते यत् जातित्वं जातिर्न भवति, यतो हि जातित्वस्य जातित्वस्वीकारे अनवस्था भविष्यति। अप्रामाणिक अनन्तकल्पना विश्रान्तिर्न भवति। अप्रामाणिकी कल्पना भवति, तस्याः कल्पनायाः विश्रान्तिर्न भविष्यति। इदानीं प्रष्टुं शक्यं कल्पनायाः विश्रान्तिः कथं न भविष्यति? कल्पनायाः विश्रान्तिस्तु भवति, भवितुमर्हति। यतो हि भवान् वदति यत् जातित्वं कुत्र भवति, तत्रैव जातित्वं भवति यत्र तावत् अनेकव्यक्तिवृत्तित्वम् अस्ति। तर्हि यदि सर्वासु जातिषु काचित् जातित्वं जातिरूपेण स्वीकृता, जातिरूपेण काचन जातित्वरूपा जातिः स्वीकृता, तर्हि सा जातित्वरूपा जातिस्तु यद्यपि सर्वत्र जातौ विद्यते, सर्वत्र जातौ विद्यते, परन्तु जातित्वे यदि काचन जातिः
स्वीक्रियते स्वीकर्तुम् इष्टा तर्हि तत्र तु एकव्यक्तिमात्रवृत्तित्वम् आयास्यति। तर्हि यदि एकमात्रवृत्तित्वम् आयास्यति चेत् तर्हि व्यक्तेरभेदः जातिबाधकस्तत्र विद्यते। अतएव जातित्वे काचन जातित्वरूपा जातिरस्ति इति नैव स्वीकर्तुं शक्यते। तत्रैवं प्रोच्यते भोः पश्यतु, यदि जातित्वं जातिः स्वीकृता तर्हि कया रीत्या तत्र अनवस्था भवति। यतोहि सर्वापि जातयः सन्ति, तासु विद्यमाना एका जातिः जातित्वं, पुनश्च एतां जातित्वजातिं स्वीकृत्य पुनश्च अन्याः या जातयः सन्ति ताः अन्याः अपि जातयः स्वीकृताः, तासु सर्वासु पुनश्च अत्र जातित्वे यदि काचन जातिरस्ति चेत् तर्हि तत्र पुनः अनवस्था। यतोहि एवं रीत्या योजनेन सर्वत्रापि तत्र जातिर्भवति पुनः तत्र जातिर्भवति इति रीत्या अनवस्था भविष्यति। तर्हि एवं पश्यतु यदि विचार्यतु तत्र केवलं चतस्रः जातयः सन्ति, घटत्वं पटत्वं मठत्वं दण्डत्वं। यदि केवलम् इमाश्चतस्रः एव जातयः सन्ति तर्हि एतासु चतस्रिषु जातिषु विद्यमाना काचन जातिरस्ति जातित्वरूपा जातिः, तर्हि एका पञ्चमा जातिः सञ्जाता। तर्हि इदानीं पञ्चजातयः सन्ति, तर्हि एतासु पञ्चसु जातिषु विद्यमाना काचित् षष्ठी जातिः स्वीकर्तव्या, काचित् षष्ठी जातिः स्वीकर्तव्या। पुनश्च तासु षट्सु जातिषु विद्यमाना काचित् सप्तमी जातिः स्वीकर्तव्या। पुनश्च तासु सप्तसु जातिषु विद्यमाना काचित् अष्टमी जातिः स्वीकर्तव्या। अनया रीत्या अनवस्था भविष्यति। यतोहि एषा परंपरा कुत्रापि विश्रान्तिं नैव एति। तर्हि यदि एतादृशी परंपरा कुत्रापि विश्रान्तिं नाधिगच्छति तर्हि जातेः जातौ जातिस्वीकारे अनवस्था आपन्ना भवति। पाश्चात्य परंपरायां बर्ट्रैंड रसेल् महोदयेन काचित् एतादृशी आशंका समुपस्थापिता विद्यते। तर्हि अत्र जातेः जातिमत्वस्वीकारे अनवस्था भवति। तर्हि तामिमाम् अनवस्थां वारयितुं नैयायिकाः एवं वदन्ति अनवस्था जातिबाधिका भवति। यतोहि इयम् अप्रामाणिकी कल्पना, अत एव जातिषु जातिः न स्वीक्रियते। यतोहि जातिषु जातिस्वीकारे पुनः सा कल्पना अग्रेपि नेतव्या भविष्यति। अतएव घटत्व पटत्व मठत्वादिषु एतासु सर्वास्वपि जातिषु काचित् जातित्वात्मिका जातिर्नास्ति। तर्हि किं तत्र जातिषु जातित्वं नास्त्येव? नव्यनैयायिकाः भवन्ति जातिषु जातित्वं विद्यते, परन्तु तज्जातित्वं जातिरूपं न भवति, तद् भवति अखण्डोपाधिरूपं। तर्हि अखण्डोपाधिरूपं भवति जातित्वम्, अतएव जातिषु जातिर्न स्वीक्रियते इति नैयायिकानां पक्षः। अतः अनया रीत्या अनवस्था भविष्यति। ताम् अनवस्थाम् अपहातुं त्यक्तुं परित्यक्तुं जातेः जातिमत्वं न स्वीक्रियते। पुनश्च आगतं रूपहानिः। किं नाम? रूपस्य स्वरूपस्य हानिः। रूपस्य स्वरूपस्य हानिः इति रूपहानिः। तर्हि रूपहानिरपि जातिबाधिका भवति। यतोहि तत्र नैयायिकैः एकः पदार्थः स्वीक्रियते विशेषरूपः पदार्थः। तर्हि विशेषेषु अयं विशेषः इति अनुगता प्रतीतिर्जायते। तर्हि अनुगत प्रतीति सद्भावात् किं सर्वेषु विशेषेषु काचित् विशेषत्वरूपा जाति स्वीकर्तव्या न वा स्वीकर्तव्या? नैयायिकाः वदन्ति यत् एतादृशी काचित् जातिः न स्वीकर्तव्या। यतोहि विशेषस्य लक्षणमेव भवति नेह सामान्य गर्भम्।
नेहसामान्यगर्भं विशेषस्य लक्षणं भवति। तर्हि यदि नेहसामान्यगर्भं विशेषस्य लक्षणं भवति अर्थात् सामान्यरहितत्वं विशेषलक्षणे योजितमस्ति, तर्हि सामान्यरहितं भवति सामान्यरहितः भवति विशेषः, तर्हि विशेषेपि यदि काचित् जातिः स्वीकृता तर्हि सामान्यरहितत्वं तत्र नागमिष्यति। अतएव विशेषस्य जातिमत्वे विशेषस्य जातिमत्वस्वीकृतौ तस्य स्वरूपस्य हानिः भवति, अतएव विशेषे जातिर्न स्वीक्रियते। तर्हि रूपहानि इति पदस्य कश्चन अन्योपि अर्थः क्रियते। रूपस्य नाम स्वतो व्यावर्तकत्वस्य हानिः, रूपस्य हानिः स्वतः व्यावर्तकत्वस्य हानिः। वस्तुतः अस्य अयम् अभिप्रायः भवति। विशेषस्य विषये प्रोच्यते नित्यः अन्त्यद्रव्यवृत्तिर्विशेषः परिकीर्तितः। अन्त्यद्रव्यवृत्तिः विशेषः नित्यः स्वीक्रियते। तर्हि अन्त्यः नाम अन्ते भवः अन्त्यः, अर्थात् यस्तावद् अन्ते भवति समाप्तौ आयाति। यतो हि नित्यद्रव्येषु वर्तमानः भवति विशेषः, पुनश्च सर्वस्मिन्नपि नित्ये द्रव्ये विशेषः एकः विशिष्टः वर्तमानः भवति। विशिष्टः नाम स्वतो व्यावृत्तः, सः स्वतो व्यावृत्तः भवति। विशेषणं यद् भवति तद् विशेषणं व्यावृत्तकं भवति। विशेषस्य इदमेव तावद् विशेषत्वं यत् इदं स्वतः एव व्यावृत्तं भवति, स्वतः एव अन्यस्माद् व्यावृत्तं भवति एतत्। अतः एव विशेषस्य विशेषत्वं स्वीक्रियते। तर्हि यदि विशेषेषु काचित् जातिः स्वीकृता तर्हि स्वतो व्यावर्तकत्वं व्याहतं भवेत्। स्वतो व्यावर्तत्वं तस्य खण्डितं भवेत्। यतो हि या तावद् व्यक्तिः जातिविशिष्टा भवति तस्याः व्यक्तेः अन्येभ्यो व्यावृत्तिः, अन्येभ्यः नाम विजातीयेभ्यो या व्यावृत्तिः भवति सा व्यावृत्तिर्जातिकृता भवति। यथा गौः भवति, सर्वामपि गां व्यक्तिं वयं व्यावृत्तां कर्तुं पारयामः। सर्वापि गोव्यक्तिः महिषादिभ्यः पृथक्कृत्य व्यावृत्य ज्ञाता भवति। तर्हि कथं व्यावृत्य ज्ञाता भवति? तत्र गोवृत्तिसामान्यं पुरस्कृत्य, गोवृत्तिसामान्यं गोत्वं पुरस्कृत्य सर्वा अपि गौव्यक्तिः अन्येभ्यः व्यावृत्ता भवति, महिषादिभ्यः व्यावृत्ता भवति। तर्हि अन्याभ्यः महिषादिव्यक्तिभ्यः गोव्यक्तिः पृथक् कृता भवति, व्यावृत्ता भवति, गोत्वं पुरस्कृत्य, गोत्वम् आधारीकृत्य। तर्हि सामान्यमेव तस्याः गोव्यक्तेः व्यावर्तकं भवति विजातीयेभ्यः। तर्हि विजातीयेभ्यः या काचिदपि व्यावृत्तिर्भवति सा व्यावृत्तिः जातिं पुरस्कृत्यैव, जातिम् आधारीकृत्यैव भवति। तर्हि यदि जातिमेव आधारीकृत्य व्यावृत्तिर्भवति चेत् तर्हि विशेषेषु यदि विशेषत्वं जातिः स्वीकृता तर्हि विशेषाणामपि व्यावृत्तिः करणीया। विशेषाणां व्यावृत्तिः कथं भवेत्? विशेषत्वं पुरस्कृत्य, विशेषत्वम् आधारीकृत्य, विशेषत्वं धृत्वा व्यावृत्तिः सा भवेत्। तर्हि सा व्यावृत्तिर्न भवेत्, नैव कर्तुं शक्या। अत एव अत्र प्रोक्तं यत् विशेषत्वम् आधारीकृत्य एतादृशी व्यावृत्तिः नैव कर्तुं शक्या। तत्र इदमेव कारणं, यदि विशेषत्वं जातिः स्वीकृता चेत् तर्हि विशेषस्य अन्येभ्यः पदार्थेभ्यः, द्रव्यात्, गुणात्, कर्मभ्यः
अन्येभ्यः पदार्थेभ्यः विशेषस्य या व्यावृत्तिः स्यात् सा व्यावृत्तिः जातिकृता स्यात्। जातिकृता भवति चेत् तर्हि विशेषस्य स्वतो व्यावर्तकत्वं भग्नं भवेत्। यदि स विशेषः विजातीयेभ्यः आत्मानं व्यावर्तयितुम् असमर्थः तर्हि कथं तावत् सजातीयेभ्यः आत्मानं व्यावर्तयितुं समर्थः भवेत्। अतएव तस्य स्वतो व्यावर्तकत्वस्य हानिः भवेत्। तर्हि रूपं भवति रूपस्य हानिः। रूपं नाम रूपस्य स्वतः व्यावर्तकत्वस्य, रूपं नाम स्वतः व्यावर्तकत्वं। तर्हि विशेषस्य स्वतो व्यावर्तकत्वं यद् भवति तद् स्वतो व्यावर्तकत्वं खण्डितं भवेत्, हतं भवेत्, व्याहतं भवेत्। यतोहि एषः नियमो भवति यत् सामान्याश्रयीभूतं यत्किञ्चिदपि भवति तत् सामान्यरूपेणैव व्यावृत्तं भवति। तर्हि सामान्यरूपेण विशेषाणां यदि व्यावृत्तिः भवति तर्हि विशेषाणां कथं स्वतो व्यावर्तकता, तर्हि विशेषाणां स्वतो व्यावर्तकत्वमपि खण्डितं भवेत्। अतएव विशेषाणां व्यावृत्तत्वं स्वतो व्यावृत्तत्वं खण्डितं भवेत्। अतएव विशेषेषु जातिः नैव स्वीकृता विशेषत्वरूपा। पुनः आयाति तर्हि अनया रीत्या रूपहानि इति पदस्य अर्थद्वयं क्रियते। एकः अर्थः भवति निःसामान्यत्वगर्भ लक्षणव्याघातरूपा रूपहानिः। यतोहि तत्र विशेषस्य लक्षणं कृतमस्ति, निःसामान्यं भवति विशेषः, विशेषपदार्थः निःसामान्यः भवति। तर्हि सामान्यरहितः भवति विशेषः, तर्हि सामान्यरहितत्वं तत्र न भवेत्। तर्हि एतल्लक्षणं यदस्ति तस्य लक्षणस्य व्याघातः भवेत्, व्याहतिः स्यात्। अतएव विशेषेषु विशेषत्वं जातिरस्ति इति न स्वीक्रियते। पुनश्च अन्यः अर्थः भवति रूपहानिः स्वतो व्यावर्तकत्वस्य हानिः। यतोहि स्वतो व्यावर्तकत्वं नाम यथा पश्यतु, यत्किञ्चिदपि यदि स्वतः प्रकाशमस्ति तर्हि तस्य प्रकाशाय किञ्चिदन्यत् नैव अपेक्षितं भवति। तथैव यदि किमपि स्वतो व्यावृत्तमस्ति तर्हि तस्य अन्यतः व्यावृत्तिकरणाय किञ्चिदन्यदपेक्षितं न भवति। परन्तु विशेषः तादृश एव पदार्थः यः स्वतो व्यावृत्तः, परन्तु यथा भवान् वदति विशेषेषु यदि विशेषत्वं जातिः स्वीकृता तर्हि विशेषस्य स्वतो व्यावर्तकत्वं खण्डितं भवेत्। कथम् एतत् स्वतो व्यावृत्तं भवेत्? विशेषस्तु अन्येभ्यः व्यावृत्तः भवति, परन्तु कथं व्यावृत्तः भवति? विशेषत्वकृतः, विशेषत्ववशाद् व्यावृत्तः भवति। तर्हि विशेषः अन्येभ्यो व्यावृत्तः विशेषत्ववशात्, तर्हि स्वतो व्यावृत्तिर्न जाता अपितु परतो व्यावृत्तिर्जाता। तर्हि अन्येषां व्यावृत्तिर्या भवति सा व्यावृत्तिः परतः भवति। केवलं विशेषस्यैव व्यावृत्तिः स्वतो भवति। विशेषस्य विषये अग्रे प्रतिपादयिष्यते। सामान्यानन्तरं विशेषस्य निर्वचनम् अपेक्षितमस्ति, तदानीम् अहं व्याख्यास्यामि विशेषस्य स्वरूपं। परन्तु विशेषस्य स्वतो व्यावर्तकत्वं भवति, परन्तु तत् स्वतो व्यावर्तकत्वं खण्डितं भवेत्। अतएव विशेषस्य स्वतो व्यावर्तकत्वं रक्षितुं तत् खण्डितं न भवेत् इति धिया विशेषेषु जातिः नैव स्वीकर्तव्या। अतएव वयं प्रोक्तं रूपहानिरपि जातिबाधिका भवति। अनन्तरं किमायाति? असम्बन्धः। कस्तावदयम् असम्बन्धः? उच्यते प्रतियोगिता अनियोगितान्यतरसम्बन्धेन समवायाभावः असम्बन्धः। अर्थात प्रतियोगिता अनियोगिता अन्यतरसम्बन्धेन समवायस्य अभावः यत्र आयाति तत्र जाति न स्वीक्रियते। यतोहि अर्थात यदि कुत्रचित् प्रतियोगिता अनियोगिता अन्यतरसम्बन्धेन समवायः नास्ति तत्र जातिः नैव स्वीकर्तव्या। यदि
केनचित् अन्यतर सम्बन्धेन समवायः अस्ति चेत् तत्र जातिबाधकं किमपि अन्यदस्ति चेत् तर्हि जातित्वं तत्र न स्वीकर्तव्यं, तस्याः तत्र जातिः न स्वीकर्तव्या। परन्तु यदि काचित् एतादृशी स्थितिर्विद्यते यत्र प्रतियोगिता अनियोगिता अन्यतर सम्बन्धेन समवायः नास्ति, तर्हि तत्र जातिः न स्वीकर्तव्या। अतएव समवाये काचित् जातिः न स्वीक्रियते, अभावेपि काचित् जातिः न स्वीक्रियते। यतो हि समवायेपि प्रतियोगिता सम्बन्धेन अनियोगिता सम्बन्धेन च समवायः नास्ति। यतो हि समवायः यत्र कुत्रचिदपि तिष्ठति तत्र स्वरूप संबंधेन तिष्ठति। तर्हि समवाये प्रतियोगिता संबंधेन किं वा अनियोगिता संबंधेन किमपि कुत्रचिदपि समवायः न तिष्ठति। तत्र अयम् अभिप्रायः, समवायानुयोगिकः समवाय प्रतियोगिको वा समवायः न भवति। अतएव समवाये जातिः न स्वीकृता, समवायत्वं जातिर्न भवति। तथैव अभाव प्रतियोगिकः अभावानुयोगिकश्च कश्चन समवायः न भवति। अतएव अभावे अभावत्वं जातिर्न भवति। अन्यत्र पश्यतु, द्रव्ये पश्यतु, द्रव्यानुयोगिकः अपि समवायः भवति, द्रव्य प्रतियोगिकोऽपि समवायः भवति। तथैव गुणे गुणानुयोगिकः अपि समवायः भवति, गुणप्रतियोगिकोऽपि समवायः भवति। तथैव कर्मणि कर्मानुयोगिकः अपि समवायः भवति, कर्म प्रतियोगिकोऽपि समवायः भवति। तथैव सामान्य प्रतियोगिकः समवायः अस्ति। सामान्यानुयोगिकः समवायः नास्ति, परन्तु सामान्य प्रतियोगिकः समवायः अस्ति। तथैव विशेषेपि विशेष प्रतियोगिकः समवायः भवति। तर्हि एतेषु प्रतियोगिता अनियोगिता अन्यतर संबंधेन समवायाभावः नास्ति। तर्हि एतेषु असंबन्धः नास्ति। अत्र तु समवाये प्रतियोगिता संबंधेनापि समवायः नास्ति, तथैव अभावेपि प्रतियोगिता संबंधेनापि समवायः नास्ति, अथ च अनियोगिता संबंधेनापि समवायः नास्ति। अतएव प्रतियोगितानुयोगितान्यतर संबंधेन समवायाभावसत्वात् समवायाभावयोः जातित्वं जातिमत्वं न स्वीक्रियते। अत्रेदं प्रष्टुं शक्यते यत् असंबन्धस्य जातिबाधकत्वे किं प्रमाणम्? असंबन्धः जातिबाधको मा भूत् का क्षतिः? तत्र उच्यते असंबन्धस्य जातिबाधकत्वम् अस्मात् कारणात् स्वीक्रियते यतो हि प्रतियोगिता अनियोगिता अन्यतर संबंधेन समवायाभावे सति यदि जातिमत्वं स्वीक्रियते तर्हि केवलं जातिमत्वमेव न स्वीकरणीयं भवति, अपितु तत्प्रतियोगिकः सम्बन्धोऽपि स्वीकरणीयः भवति। किं वा तदनुयोगिकः सम्बन्धोऽपि स्वीकरणीयः भवति। तर्हि तदनुयोगिकत्व तदनुप्रतियोगिक समवायस्यापि स्वीकरणीयत्वात् गौरवं भवेत्। अतएव तादृशगौरवभिया प्रतियोगितानुयोगितान्यतर संबंधेन यत्र समवायाभावः तत्र समवायाभावयोः जातिः न स्वीक्रियते। तर्हि अनया रीत्या एतेषां षण्णां जातिबाधकानाम् एवं निरूपणं कृतं। व्यक्तेरभेदस्तुल्यत्वं संकरोथा नवस्थितिः रूपहानि रसंबन्धः जातिबाधक संग्रहः। तर्हि अनया रीत्या एते षड् जातिबाधकाः भवन्ति। एतेषां कस्यचिदपि सत्त्वे जातित्वं न स्वीक्रियते इति जातिबाधकनिरूपणम् अद्य कृतम्। अद्य अत्रैव विरम्यते। धन्यवादाः।